वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायाः कृते भवद्भ्यः सर्वेभ्यः स्वागतं व्याहरामि। अहं श्रीपाद सत्यनारायणमूर्तिः। अद्य वैयाकरणसिद्धान्तलघुमञ्जूषायां निपातार्थप्रकरणे नयर्थविचारे चतुर्थम् अंशं पाठयामि। अस्य पाठस्य मुख्याः अंशाः भवन्ति। प्रथमः अंशः नयः आरोपितत्वार्थद्योतकत्वे भाष्यं प्रमाणतया प्रदर्श्यते। किं तद्भाष्यम् अथवा सर्वे एते शब्दाः इत्यादि नयसूत्रस्थं भाष्यं। द्वितीयः अंशः भेदः नयर्थः स च विशेषणम् इति भूषणकृता प्रतिपादितं वर्तते तन्मतविचारः। तृतीयः अंशः नानुयाजेषु ये यजामहं करोति अनुयाजभिन्नेष्विति पर्युदासयिति मीमांसकाः अन्यथा विकल्पापत्तिः। चतुर्थः अंशः भ्रमात्मक प्रतियोगी प्रसिद्ध्या प्रसज्य प्रतिषेधेपि न विकल्पापत्तिः इति। तदुत्तरम् आहार्य शाब्दबोधो न इति अश्रद्धेयमेव इति प्रतिपादनम्। अन्तिमः अंशः निषेधशास्त्रपर्यालोचनं विना सामान्यशास्त्रपर्यालोचनमात्रेण प्रतियोगी प्रसिद्धिः इति उपपादनं। तद्विषये भाष्यं प्रमाणत्वेन प्रदर्शनम्। एते अस्य पाठस्य मुख्याः अंशाः। उपोद्घातः संदेहात् गौरादिवर्ण विशिष्टं दृष्ट्वा ब्राह्मणोऽयम् इति अध्यवस्यति। ततः उपलभते नायं ब्राह्मणः अब्राह्मणोऽयम् इति नैसूत्रस्थं भाष्यम् आरोपितत्वे प्रमाणम्। आरोपितत्वं न नयर्थः भेदः तदर्थः स च विशेषणम् इति भूषणकारस्य मतम्। तन्मतं निरस्तं ग्रन्थकृता प्रतियोग्यभावौ तुल्ययोगक्षेमौ। नानुयाजेषु ये यजामहं करोति अत्र अनुयाजभिन्नेष्विति पर्युदासः अन्यथा विकल्पापत्तिः भवति वाक्यभेदापत्तिरपि भवति इति मीमांसकैरुक्तम्। निषेधशास्त्र अनालोचने प्रथमतः सामान्यशास्त्र आलोचनादेव भ्रमात्मक प्रतियोगी प्रसिद्धिः भवति। अतः प्रसज्य प्रतिषेधेपि विकल्पापत्तिरूपदोषः नास्ति इति उपपाद्यते। आहार्य प्रतियोगी ज्ञानात् प्रतियोग्यपि आहार्य एव इति आहार्य भ्रमात्मक प्रतियोगी प्रसिद्धिः। विधेरत्यन्तबाधे उपजीव्य विरोधापत्तिः विकल्प साधकतया उक्ता मीमांसकैः। तत्र विचारः प्रवर्तते। सामान्य विशेषस्थले विकल्पाभावे द्वन्द्वे च विभाषाजसि इत्यादीनां चारितार्थ्यम् इति उपपाद्यते। शास्त्रप्राप्तस्य प्रतिषेधे विकल्प अनङ्गीकारे जैमिनि विरोधः आगच्छति किल इति तत्र विचारः। भिन्न विषयस्थले प्रतिषेध विषये द्वयी गतिः इति उपपादनम्। नयः आरोपितत्वार्थद्योतकत्वे भाष्यान्तरं प्रमाणत्वेन इदानीं प्रदर्श्यते। नैसूत्रे भाष्ये अथवा सर्वे एते शब्दाः गुणसमुदायेषु वर्तन्ते ब्राह्मणः क्षत्रियः वैश्यः शूद्र इति समुदायेषु वृत्ताः शब्दाः अवयवेष्वपि वर्तन्ते तद्यथा पूर्वे पञ्चालाः तैलं भुक्तम् एवमयं ब्राह्मणशब्दः गुणसमुदाये प्रवृत्तः अवयवेष्वपि वर्तते जातिहीने गुणहीने च। एवं रीत्या भाष्यम्। तदुत्तरं भाष्ये किमुक्तं संदेहात्
एतावत् गौरं शुच्याचारं पिङ्गलं कपिलकेशं दृष्ट्वा अध्यवस्यति ब्राह्मणोऽयम् इति। ततः उपलभते नायं ब्राह्मणः अब्राह्मणोऽयम्। एवं तत्र भाष्यं। तत्र तपश्रुताभ्यां रहितः परन्तु जात्या ब्राह्मणः, तत्र अब्राह्मणशब्दः प्रयुज्यते इति भाष्यं। तथा तपश्रुताभ्यां सहिते ब्राह्मणत्वरहिते क्षत्रियादौ अब्राह्मणशब्दः प्रयुज्यते। गुणसमुदायवति शक्तस्य ब्राह्मणशब्दस्य अर्थे कतिपयगुणाभावप्रतिपादनाय तत्र अब्राह्मणः इति नै प्रयुज्यते। तत्र ब्राह्मणः इत्युक्तौ कतिचन गुणाः सन्ति, केचन गुणाः न सन्ति। केषाञ्चित् गुणानाम् अभावप्रतिपादनाय नयः प्रयोगः। ब्राह्मणत्वादि गुणसत्ता प्रतिपादनाय परन्तु ब्राह्मणत्ववान् कतिपयगुणाः न सन्ति, तदर्थं नयः प्रयोगः। ब्राह्मणत्व धर्मविशिष्टः इति प्रतिपादनाय ब्राह्मणशब्दप्रयोगः। एवञ्च निवृत्तगुणानां निवृत्तिप्रतिपादनाय नयः प्रयोगः। केवलं ब्राह्मणः इत्युक्तौ ब्राह्मणत्ववान् इत्यर्थः। परन्तु ब्राह्मणत्वं वर्तते, तत्र कतिपयगुणाः न सन्ति। तदर्थं किं तत्र उच्यते? कतिपयगुणाः न सन्ति, नयः प्रयोगः इति एकः विषयः। जात्या ब्राह्मणः। एवञ्च आरोपस्यैव शब्दप्रयोगकारणत्वात् बोद्धुरपि तदारोपविषयस्यैव प्रतीतेः, अर्थात् आरोपितब्राह्मणत्ववान् इति वक्तुः अभिप्रायः। बोद्धुरपि तथा शब्दप्रयोगः नै घटितः कृतः, अतः आरोपितब्राह्मणत्ववान् इति बोद्धुरपि एतादृशः बोधः जायते इति। अस्मिन् पक्षेपि आरोपितत्वार्थद्योतकत्वमेव नयः इति मंजूषा व्याख्याने अस्मद्गुरुचरणैः उपपादितं वर्तते। एवञ्च अब्राह्मणः ब्राह्मण एव, परन्तु कतिचन गुणाः न सन्ति, तत्र अब्राह्मणः इति शब्दः प्रयुज्यते। नै ज्योत्यः भेदः विशेषणम्। एतावत्पर्यन्तं किमुक्तं? नै सूत्रस्थं भाष्यं नयः आरोपितत्वार्थद्योतकत्वे प्रमाणत्वेन प्रदर्शितम्। आरोपितब्राह्मणत्ववान् इति। नैज्योत्यः भेदः विशेषणं। तत्र अब्राह्मणः इत्युक्तौ जात्या ब्राह्मणः कतिपयगुणरहितः तत्रापि प्रयुज्यते। जातिहीनः परन्तु कतिपयगुणसहितः। ब्राह्मणे ये धर्माः वर्तन्ते पूजादिकं, तादृशधर्माः ब्राह्मणभिन्ने क्षत्रियादौ वर्तन्ते, परन्तु जात्याहीनः तत्रापि अब्राह्मण इति शब्दः प्रयुज्यते। तत्रापि आरोपितत्वं नया ज्योत्यते, आरोपितब्राह्मणत्ववान्। अत एव भाष्ये किमुक्तं? सन्देहात् इति एवं रीत्या तत्र उपपादितं वर्तते। नैज्योत्यः भेदः विशेषणम् इति भूषणकृता प्रतिपादितं वर्तते। तत्तु न युक्तम् इति उपपाद्यते। इदानीं कुतः न युज्यते? तान्त्रिकविरोधात् इति। तान्त्रिकविरोधः नाम नैयायिकवचनविरोधः। कथं? तदेव उपपाद्यते। तत्र प्रतियोग्यभावौ तुल्ययोगक्षेमौ इति नैयायिकोक्तिः। अतः
నైవాచ్య భేదస్య విశేషణత్వం ఇతి యత్ భూషణకృత ప్రతిపాదితం వర్తతే తత్తు నయుక్తం. యత్ర ప్రతియోగినః ప్రకారత తత్రైవ తదభావస్యాపి ప్రకారత్వం. యత్ర ప్రతియోగినః విశేష్యత తత్ర తదభావస్యాపి విశేష్యత్వం. ఏవం రీత్యా ప్రతియోగ్యభావౌ తుల్యయోగక్షేమౌ ఇది నైయాయికవచనస్య అర్థః. అత్ర శంకా జాయతే ఆరోపితత్వం నయా ద్యోచ్యతే ఇత్యుచ్యతే. తర్హి న ఘటః అఘటః తత్ర భవదుక్తరీత్యా బోధః కథం వక్తవ్యः ఆరోపితः ఘటః ఇది వక్తవ్యం. ఇది జ్ఞానం జాయతే కిల ఆరోపితత్వం నయా ద్యోచ్యతే ఆరోపితో ఘటః ఇది జ్ఞానం జాయతే ఇది వక్తవ్యం. తర్హి గ్రాహ్యాభావ అనవగాహిత్వాత్ తజ్ఞానస్య అర్థాత్ ఘటభిన్నః ఇది బోధః తత్ర నైవ జాయతే ఆరోపితఘటః ఇది జాయతే. తర్హి తజ్ఞానస్య ప్రతిబంధకత్వం న స్యాత్ కిల ఇది ఆక్షేపः కృతः. తస్య సమాధానముచ్యతే బాధబుద్ధి ప్రతిబంధకతాపి ప్రకృతే యథానుభవం కల్ప్యతే అతః తదనురోధేన న ఋష్యనుభవ సిద్ధబోధస్య అన్యథాభావ కల్పనం ఉచితం అర్థాత్ నోచితం. తదనురోధేన ఋష్యనుభావ సిద్ధ బోధస్య అన్యథా కల్పనం ఉచితం నైవ భవతి. ప్రతియోగ్యభావౌ తుల్యయోగక్షేమౌ ఇది వచనేన ప్రతియోగ్యధికరణమేవ అభావస్యాపి అధికరణం వినిగమనా విరహాత్. యథా ఘటవద్భూతలం భూతలం ప్రతియోగినః అధికరణం ఏవంచ ఘటాభావస్యాపి భూతలమేవ అధికరణం ఇది ప్రతియోగ్యధికరణమేవ అభావాధికరణం. నయః అభావే యత్ ప్రతియోగ్యధికరణం తత్ నైసమభివ్యాహారే అభావాధికరణం ఇది తస్యాభిప్రాయः. మీమాంసకమతం ఉపపాద్యతే గ్రంథోక్తదిశ ఆపస్తంభసూత్రోక్తం ఏకం వాక్యం తత్ర మీమాంసకానాం ఆశయः కీదృశः ఇది ఉపపాద్యతే. నానుయాజేషు ఏ యజామహం కరోతి ఇది ఆపస్తంభసూత్రోక్తం. తత్ర నానుయాజేషు ఇతి పర్యుదాసో వా ప్రసజ్య ప్రతిషేధో వా ఇది ప్రశ్నః కృతः. తత్ర మీమాంసకైః కిముక్తం అత్ర పర్యుదాస ఏవ అనుయాజభిన్నేషు ఇది వక్తవ్యం. నతు అనుయాజేషు ఏ యజామహం న కరోతి తథా క్రియాయాం అన్వయః అర్థాత్ ప్రసజ్య ప్రతిషేధः ఇది నైవ వక్తవ్యం. యది ప్రసజ్య ప్రతిషేధः తర్హి విధాన ప్రతిషేధయోః శాస్త్రీయత్వాత్ వికల్పాపత్తిః అర్థాత్ పక్షే విధానం పక్షే నిషేధः ఇది మీమాంసకైరుక్తం. ఏవం యది ప్రసజ్య ప్రతిషేధः స్వీక్రియతే తర్హి వాక్యభేదోపి స్యాత్ ఇది దోషద్వయం ప్రదర్శ్య నానుయాజేషు ఇత్యాది గ్రంథ సందర్భే పర్యుదాసం ఉపపాదితవంతః మీమాంసకాః. తదేవ వివ్రియతే. నానుయాజేషు ఏ యజామహం కరోతి అత్ర కరోతి క్రియాయాః కారకాకాంక్షత్వేన వినిగమనా విరహాత్ సకల కారక విశిష్టాం భావనాం ప్రతియోగిభూతాం ఉద్దిశ్య అభావస్య విధిః అనుయాజేషు వక్తవ్యః. నామ అనుయాజేషు ప్రతియోగిభూతాం ఉద్దిశ్య అభావస్య విధిః నామ అనుయాజ అభావః నామ అభావః విధేయః స్యాత్. తర్హి కిం ఆగతం ఇత్యుక్తౌ భావనాం ఉద్దిశ్య
అభావ విధానే ఉద్దేశ్యస్య ప్రతియోగినః ప్రసిద్ధిః అపేక్ష్యతే. యథా ఘటాభావః ఇత్యుక్తం ఘటముద్దిశ్య అభావః इति घटप्रतियोगिकः अभावः. यदा घटाभावः तर्हि तत्र किम् अपेक्ष्यते? प्रतियोगिनः प्रसिद्धिः अपेक्ष्यते. एवमेव प्रकृतेऽपि अनुयाज अभावः इत्युक्तौ प्रतियोगिनः प्रसिद्धिः अपेक्ष्यते प्रसज्य प्रतिषेधस्थले, प्रसज्य प्रतिषेधाङ्गीकारे. अतः उद्देश्यस्य प्रतियोगिनः प्रसिद्ध्यर्थं प्रतियोगिनः उद्देश्यस्य प्राप्ति सापेक्षता. अर्थात् प्रथमतः प्राप्तिः, प्राप्तौ सत्यां तदनन्तरं निषेधः. प्राप्तिः इत्युक्तौ कदाचित् रागतः प्राप्तिः. न कलञ्जं भक्षयेत्. रागतः प्राप्तौ सत्यां तत्र विधानं नास्ति. प्रागतः प्राप्तौ सत्यां अत्र न कलञ्जं न भक्षयेत् इति निषेधः उच्यते. रागेण कलञ्जभक्षणादेः इष्टसाधनत्वावगत्य प्रसक्त्याः कलञ्जभक्षणभावनायाः न कलञ्जम् इति निषेधशास्त्रेण निवृत्तिविषयत्वे अवगते. अर्थात् तद्विषयककलञ्जभक्षणादेः अनिष्टसाधनत्व आक्षेपात् कलञ्जभक्षणात् निवृत्तिः. प्रकृते नानुयाजेषु ये यजामहं करोति. तत्र प्रकृते ये यजामहं करोति इति शास्त्रे एव प्राप्तिः. प्रथमतः प्राप्तिः निषेधः उच्यते, तदर्थं प्राप्तिः अपेक्ष्यते. अथवा रागतः प्राप्तिः, अत्र रागः कोऽपि नास्ति. अतः तद्विधायकं किञ्चित् शास्त्रं प्रतियोगि प्रसिद्ध्यर्थम् अपेक्ष्यते. अतः प्रकृते तथा नास्ति. अतः पर्युदासः कुतः? विकल्पापत्तिः एवं वाक्य भेदापत्तिश्च इति मीमांसकैरुक्तम्. तत्रैव ग्रन्थ संदर्भे अनुयाज विषये यजतिषु ये यजामहं करोति इति ततः पूर्ववाक्येन प्राप्तिः इति मीमांसक नैयायिक ग्रन्थकाराः वदन्ति. शास्त्रप्राप्तिः इत्युक्तं प्राप्तिः इत्युक्तौ अत्र वर्तते केन प्राप्तिः इति आलोचनीयम्. अनुयाज विषये यजतिषु ये यजामहं करोति इति ग्रन्थः प्रदर्शितः, परन्तु टीकाकाराः कलाटीकाकाराः उपपादयन्ति अयं सन्दर्भः न युक्तः. अर्थात् यजतिषु ये यजामहं करोति इति तु न तस्य पुष्पायमानत्वात्, किन्तु प्राप्तिः वर्तते. केन प्राप्तिः? तत्र मतभेदः. ओ श्रावय इति चतुरक्षरम्, अस्तु श्रौषट् इति चतुरक्षरं, यजेति द्व्यक्षरं, ये यजामहे इति पञ्चाक्षरं, द्व्यक्षरो वषट्कार एष वै सप्तदशाक्षरः प्रजापतिर्यज्ञमन्वायत्तं वेद इत्यनारभ्य अधीतवाक्येन इत्यर्थ इति कलाटीकाकारैः स्पष्टीकृतं भवतु. तत्र यजतिषु ये यजामहं करोति इति वाक्यं वा अथवा ये यजामहे इति पञ्चाक्षरम् इति टीकोक्तदिशा एतद्वा भवतु, परन्तु अत्र प्राप्तिः अस्ति इति एतैः विव्रियते. सा च प्राप्तिः शास्त्रविहितत्वात् प्रमारूपा. यजतिषु ये यजामहं करोति, अतः शास्त्रविहितत्वेन
प्रमात्मिका प्राप्तिः अभावज्ञाने प्रतियोगिज्ञानस्य हेतुत्वात् उपजीव्या च इति शास्त्रकल्पितवाक्यप्राप्तायाः तत्प्राप्तेः शास्त्र अप्रामाण्यप्रसंगेन बाधायोगात् विकल्पापत्तिः कदा प्रसज्य प्रतिषेधांगीकारे विकल्पापत्तिः इष्यते वा न विकल्पापत्तिः नेष्यते विकल्पे च मीमांसकैः कतिचन दोषाः प्रदर्शिताः अतः नानुयाजेषु इत्यत्र पर्युदास एव न तु प्रसज्य प्रतिषेधः इति मीमांसकानाम् आशयः अर्थात् यत् मीमांसकमतं वर्तते पर्युदास एव न प्रसज्य प्रतिषेधः यदि प्रसज्य प्रतिषेधः तर्हि विकल्पापत्तिः वाक्यभेदापत्तिश्च इति यत् मीमांसकानां मतं वर्तते तत्तु मंजूषाकृत आलोचितं वर्तते तत्तु न युक्तम् इत्यादि ग्रन्थसन्दर्भेण प्रत्याख्यातं तदेव एकवारम् आलोचयामः तत्र किमुक्तं ग्रन्थे एकवारं विवरणं करोमि निषेधशास्त्र अनालोचने प्रथमं सामान्यशास्त्र आलोचनादेव भ्रमात्मक प्रतियोगी प्रसिद्ध्या प्रमात्मक अभावबोध संभवेन प्रतियोगी प्रसिद्ध्यर्थं निषेधापेक्षायाः अभावेन प्रसज्य प्रतिषेधेपि विकल्पापत्तिरूप दोषः नास्ति इति पूर्वं किमुक्तं प्रतियोगी प्रसिद्ध्यर्थं निषेधापेक्षा वर्तते तर्हि विकल्पापत्तिः इत्युक्तं तथा नास्ति निषेधस्य अपेक्षैव नास्ति प्रतियोगी प्रसिद्ध्यर्थं सामान्यशास्त्र पर्यालोचनेनैव भ्रमात्मक प्रतियोगी प्रसिद्धिः अतः प्रसज्य प्रतिषेधेपि तत्र नानुयाजेषु इत्यत्र विकल्पापत्तिरूप दोषः नास्ति अत्र शंका क्रियते प्रत्यक्षत्वात् प्रथमं निषेधशास्त्रस्यैव आलोचने विशेषदर्शनसत्त्वेन सामान्यशास्त्रतः भ्रम अनुत्पत्त्या भ्रमात्मक प्रतियोगिनः अप्रसिद्धौ तादृश प्रतियोग्युद्देश्यक तदभाव प्रमायाः अनुपपत्तिः किल इति आक्षेपः कृतः भ्रमात्मक प्रतियोगिनः प्रसिद्धिः इत्युक्तं परन्तु मदुक्तरीत्या भ्रमात्मक प्रतियोगिनः प्रसिद्धिः नास्ति इति चेत् समाधीयते निषेधशास्त्रस्य प्रथमम् आलोचनम् इति भवता उच्यते आलोचनं नाम किं वाक्यज्ञानं वा वाक्यार्थज्ञानं वा इति परिशीलनीयं वाक्यज्ञानम् इति वक्तुं नैव शक्यते कुतः वाक्यज्ञानमात्रेण विशेषदर्शनं नैव सम्भवति भवतु वाक्यार्थज्ञानं वाक्यार्थज्ञानम् अपि अत्र हेतुः न भवति कुतः अभावबुद्धिं प्रति प्रतियोगिज्ञानस्य कारणत्वेन प्रतियोग्यप्रसिद्ध्या तदसम्भवः किञ्च निषेधशास्त्रस्य प्रथमम् आलोचने बाधबुद्धेः सत्त्वेन विधिवाक्यात् प्रमा दुरुपपादा इति विकल्पापत्युक्तिः स्वप्नेपि न सम्भवति भवता किमुक्तं निषेधशास्त्रस्य प्रथमम् आलोचने बाधबुद्धेः सत्त्वेन विधिवाक्यात् प्रमा दुरुपपादा अतः विकल्पापत्तिः इत्युक्तं विधिवाक्यात् प्रमा दुरुपपादा विकल्पापत्तिः स्वप्नेपि उक्तरीत्या विकल्पापत्तिः नैव सम्भवति पुनः आक्षेपः क्रियते
कैश्चित् आक्षेपः कथम् अप्रसिद्धप्रतियोगिकायाः अपि अभावबुद्धेः स्वीकारेण तन्मते विधिवाक्यतः पूर्वमेव निषेधज्ञानसम्भवेन पूर्वोक्तदोषः तदवस्थ एव किल। अर्थात् अस्य ग्रन्थस्य अयम् अभिप्रायः प्रतियोग्यप्रसिद्ध्या तदभावप्रमायाः अनुपपत्तिः तर्हि प्रतियोगिप्रसिद्ध्यर्थं निषेधापेक्षायाः सत्त्वेन प्रसज्यप्रतिषेधे विकल्पापत्तिरूपदोषः तदवस्थ एव किल। अतः प्रसज्यप्रतिषेधः मास्तु पर्युदास एव विकल्पापत्तिरूपदोषवारणाय इति चेत् तत्र समाधानमुच्यते। यद्वा इत्यादिना मञ्जूषायां निरूपितं वर्तते। निषेधशास्त्रस्य प्रथमालोचनविषये इच्छायाः उत्तेजकस्य सत्वात् आहार्यभ्रमात्मिका प्रतियोगिप्रसिद्धिः भवतु नाम आहार्यभ्रमात्मिका आहार्यं नाम बाधकालीन इच्छाजन्यं ज्ञानं हृदे वन्यनुमितिः मे भूयात् इति हृदे वन्यर्नास्ति इति बाधज्ञानं वर्तते। तथापि हृदे वह्निरस्ति इति ज्ञानं मे भवतु इति इच्छा यदि वर्तते तदानीम् आहार्यात्मकं तादृशं ज्ञानं भवत्येव। एवञ्च प्रकृतेपि आहार्य भ्रमात्मिका प्रतियोगि प्रसिद्धिः भवत्येव। एतादृशी व्यवस्था अवश्यम् अंगीकार्य अन्यत्रापि अपेक्ष्यते। कथमित्युक्तौ नान्तरिक्षे जुहोति इति। अंतरिक्षं नाम अनावृतप्रदेशः, हृदे वह्निर्नास्ति। एतादृशस्थलेषु भ्रमात्मिका प्रतियोगि प्रसिद्धिः सर्वैः अंगीकार्यते। एवमेव उपपादनीयम्। वह्नित्वेन वह्निः, हृदत्वेन हृदः, खण्डशः प्रसिद्धिः इति तथा वक्तुं न शक्यते। प्रतियोगि प्रसिद्धिः नाम यस्य प्रतियोगिता पर्याप्त्यधिकरण प्रसिद्धिः। पर्याप्त्यधिकरणं वह्नित्वेन हृदस्य प्रतियोगिनः प्रसिद्धिः अथवा घटत्वेन वह्नेः प्रसिद्धिः भ्रमात्मक प्रतियोगि प्रसिद्धिः नाम आहार्यमेव भवति। अतः भवन्मतेपि वह्नेः हृदवृत्तित्वं नैव प्रसिद्धम्। अतः अवश्यम् आहार्य भ्रमात्मक प्रतियोगि प्रसिद्धिः अंगीकार्य। पुनः शङ्कते अनाहार्य प्रतियोगि ज्ञानस्यैव अभावबुद्धिं प्रति कारणत्वम्। अतः आहार्य भ्रमात्मिका प्रतियोगि प्रसिद्धिः इति कथनं न युक्तं किल, सुतरां नोचितम् इति चेत् समाधीयते। प्रतियोगि ज्ञानस्य अभावकारणत्वम्। तथापि तत्कारणतावच्छेदककोटौ अनाहार्यत्वनिवेशे प्रमाणं नास्ति। एवञ्च अभावबुद्धिं प्रति प्रतियोगि ज्ञानं कारणं तावन्मात्रमेव कल्प्यते। ततश्च आहार्य भ्रमात्मक प्रतियोगि प्रसिद्धिः अस्त्येव इति तस्य आशयः। किञ्च अभावबुद्धिं प्रति प्रतियोगि ज्ञानं कारणम् इति कार्यकारणभावः नैव स्वीक्रियते। तदपेक्षया व्यापकः कार्यकारणभावः स्वीक्रियते। कथं? ससंबंधिक पदार्थ ज्ञानं प्रति संबंधितावच्छेदक प्रकारक ज्ञानस्य विशेषणतावच्छेदक प्रकारक ज्ञानस्य वा कारणत्वम् इति व्यापकः कार्यकारणभावः स्वीक्रियते। अस्मिन् पक्षेपि आहार्य
అనాహార్య సాధారణ జ్ఞానత్వేనైవ హేతుత్వం సంబంధితావచ్ఛేదక ప్రకారకం విశేషణతావచ్ఛేదక ప్రకారకం వా జ్ఞానం ఆహార్యం అనాహార్యం వా కారణం ఇది ఫలితం. ఆహార్య ప్రతియోగి జ్ఞానాత్ ప్రతియోగ్యపి ఆహార్య ఏవ భవతి. అతః ఆహార్య భ్రమాత్మక ప్రతియోగి ప్రసిద్ధ్యా అభావబోధ సంభవేన ప్రసజ్య ప్రతిషేధేపి వికల్పాపత్తిః నాస్తి. పునః ఆక్షేపः క్రియతే ఏతావతా యదుక్తం తత్ ప్రత్యక్షే ఏవ నిర్వాహः భవతి నతు శాబ్దే. శబ్దాత్ పరోక్ష జ్ఞానమేవ జాయతే. పరోక్ష జ్ఞానస్య ఫలం కిం? సంశయ నివారకత్వం. శాబ్దాత్ ఆహార్య శాబ్దబోధే తస్య తత్ఫలత్వభంగః కిల ఇతి చేత్ తత్ర సమాధానముచ్యతే. ఆహార్య శాబ్దబోధో న ఇత్యత్ర ప్రమాణం నాస్తి. తద్వచనం సుతరాం అశ్రద్ధేయమేవ. శబ్దాత్ అపరోక్ష జ్ఞానమపి జాయతే. యథా దశమస్త్వమసి తత్వమసి ఇత్యాదికం ఉదాహరణ జాతం. పూర్వత్రా సిద్ధం అన్యత్రాపి ఆహార్యం అపేక్ష్యతే. కుత్ర? పూర్వత్రా సిద్ధం ఆహార్యస్యాపి అర్థవ్యవస్థాపకత్వం దృశ్యతే. తత్ర సిద్ధే అసిద్ధత్వం ఆరోప్యతే. అత్ర ఆరోపः నామ ఆహార్యం. అతః ఆహార్యస్యాపి అర్థవ్యవస్థాపకత్వం. హృదేవర్నిర్నాస్తి ఇత్యతః వహ్నౌ హృదవృత్తిత్వాభావబోధः జాయతే ఇది నైయాయికైరుక్తం. తత్తు నయుక్తం. కుతః హృదేవర్నిర్నాస్తి? నైయాయికైకిముక్తం హృదవృత్తిత్వాభావవాన్ వహ్నిః ఇతి. భూతలవృత్తిత్వాభావవాన్ ఘటః ఇది ఏవం రీత్యా బోధం భూతలేన ఘటః హృదేవర్నిర్నాస్తి ఇత్యాదౌ బోధం వర్ణయంతి. వస్తుతః తత్తు నయుక్తం. కుతః? హృదే భూతలే అధికరణకారకం. కారకస్య కుత్ర అన్వయः? క్రియాయాం అన్వయः. అధికరణం కారకం తస్య సాక్షాత్ క్రియాయాం అన్వయः నాస్తి. మాస్తు నామ పరంతు కర్తృకర్మ ద్వారా అధికరణకారకస్య క్రియాయామేవ అన్వయः. అతః నైయాయికోక్తः బోధः నోచితः. కింటు హృదాధికరణక వహ్నికర్తృక సత్తాభావः పూర్వోపపాదితం ఏతత్ సర్వం ఏవమేవ బోధः అంగీకార్యः. ప్రసజ్య ప్రతిషేధः తస్య కోవార్థः? ప్రసక్తం నిషిధ్యతే ఇత్యస్య ప్రసంజనార్హం ఇత్యర్థः. ఏవంచ ప్రసంజనార్హస్య ప్రతిషేధः. యది నిషేధः న స్యాత్ తర్హి స్యాదేవ సామాన్యేన ప్రసక్తిః ఇది మంజూషాయాం స్పష్టీకృతం. ఏవంచ శాస్త్రప్రాప్తస్య ప్రతిషేధే వికల్పాపాదనం మీమాంసకోక్తం నయుక్తం. ఏవంచ నానుయాజేషు ఇత్యత్ర న ప్రసజ్య ప్రతిషేధः శాస్త్రీయ విహిత ప్రతిషిద్ధత్వాత్ వికల్పాపత్తిః ఇది మీమాంసకోక్తం నయుక్తం ఇది గ్రంథకారస్య ఆశయः. ప్రసక్తస్య ప్రతిషేధో న కింటు ప్రసంజనార్హస్య ఇత్యుక్తం. అతః ప్రసజ్య ప్రతిషేధ పక్షే వికల్పాపత్తి రూప దోషः నాస్తి. శాస్త్రప్రాప్తస్య ప్రతిషేధే వికల్పాపత్తిః ఇతి కిల మీమాంసకైరుక్తం. తత్ర దోషాంతరం ఉచ్యతే. విద్యుపమర్దకత్వేన విధేరపి
నిషేధస్య బలీయస్త్వం. అత ఏవ కిముక్తం నిషేధాశ్చ బలీయాంసః భాష్యకారైః స్పష్టీకృతం. న లుమతాంగస్య ఇతి సూత్రభాష్యే ఉత్తరపదత్వే చాపదాది విధౌ ప్రతిషేధః ఇతి వార్తిక వ్యాఖ్యానావసరే కిముక్తం అస్తి చ ప్రత్యయలక్షణేన సర్వనామస్థానపరతేతి కృత్వా ప్రతిషేధాశ్చ బలీయాంసో భవంతి ప్రతిషేధ ప్రాప్నోతి ఇత్యుక్తం భాష్యే. కించ విధేః అత్యంతబాధే ఉపజీవ్య విరోధాపత్తి వికల్ప సాధకత్వేన ప్రతిపాదితం వర్తతే మీమాంసకైః. వస్తుతస్తు ఉపజీవ్య విరోధః వికల్పవాదినోపి భవత్యేవ. తదేవత్ర వివ్రియతే. యజతిషు ఏ యజామహం కరోతి ఇతి. కథం యాగత్వావచ్ఛేదేన ఏ యజామహ కర్మక భావనారూప వాక్యార్థః నానుయాజేష్వితి నిషేధస్య ఉపజీవ్యః. యస్మిన్ అనుయాజే ఏ యజామహ అకరణం తదంశే ఉపజీవ్యస్య విరోధః. ఏవంచ శాస్త్రవిహితస్య ప్రతిషేధే వికల్పాపత్తేః న ప్రసజ్య ప్రతిషేధః కింటు పర్యుదాసః ఇతి మీమాంసకైః యదుక్తం తత్తు నయుక్తం. అతః వికల్పాపత్తేః అత్ర పర్యుదాసః నతు ప్రసజ్య ప్రతిషేధః ఇతి హేతోః అయుక్తత్వేన తేన హేతునా ప్రసజ్య ప్రతిషేధ నిరాసః నయుక్తః. వాక్యభేదాపత్తేః పర్యుదాసః ఇతి తత్వం, వికల్పాపత్తేః ఇతి కథనం తావత్ నోచితం. సామాన్య విశేషస్థలే వికల్పాభావాదేవ ద్వంద్వే చ విభాషాద్యసి ఇత్యాదీనాం చారితార్థ్యం. అన్యథా సర్వాదీని సర్వనామాని ద్వంద్వే చ ఇతి విధి నిషేధాభ్యాం వికల్పలాభే విభాషాద్యసి పునః వికల్ప విధాయకం సూత్రం కిమర్థం తత్ వ్యర్థం స్యాత్. పర్యుదాసవత్ ప్రసజ్య ప్రతిషేధేపి వికల్పాభావాదేవ సుడనపుంసకస్య ఇతి సూత్రే భాష్యే షి సర్వనామస్థానం సుడనపుంసకస్యేతి చేత్ జసి షి ప్రతిషేధ ప్రాప్నోతి ఇతి దోషమాశంక్య కిముక్తం తత్ర నా ప్రతిషేధాత్ యదన్యత్ నపుంసకాదితి నపుంసకే న వ్యాపారః ఇతి తత్ర సమాహితం వర్తతే. ప్రసజ్య ప్రతిషేధాశ్రయణేన పూర్వపక్షః పర్యుదాసాశ్రయణేన చ సిద్ధాంతః. తదుత్తరం ప్రసజ్య ప్రతిషేధేపి దోషో నాస్తి ఇత్యాశయేన తమాశ్రిత్య కిముక్తం అప్రాప్తేర్వా అథవా అనంతరాయా ప్రాప్తి సా నిషిధ్యతే ఇది సమాధానాంతరముక్తం. ఇత్థం ప్రసజ్య ప్రతిషేధయోః భాష్యకృత సమఫలత్వముక్తం. ఏవంచ శాస్త్రప్రాపితస్య ప్రతిషేధే వికల్పాపత్తిః ఇది మీమాంసకోక్తం నయుక్తమితి మంజూషాకారాణాం అభిప్రాయః. నిషేధశాస్త్ర పర్యాలోచనం వినా సామాన్యశాస్త్ర పర్యాలోచన మాత్రేణ ప్రతియోగి ప్రసిద్ధిః ఇది పూర్వముక్తం వర్తతే. తత్ర భాష్యం ప్రమాణత్వేన ప్రదర్శ్యతే. నవేతి విభాషా తత్ర సూత్రే భాష్యే నవాశబ్దః ఏక ఏవ నిపాతః ప్రతిషేధవాచకః. నవాశబ్దార్థస్య విభాషా సంజ్ఞాయాం విద్యనిత్యత్వం అనుపపన్నం ప్రతిషేధ సంజ్ఞాకరణత్వాత్ విధేరనిత్యత్వం నోపపద్యతే. శుషావ శుశువతుః శుశువుః శిష్వాయ శిష్వియతుః శిష్వియుః. కిం కారణం ప్రతిషేధస్య ఇయం సంజ్ఞా క్రియతే నవా ఇది ప్రతిషేధస్య. తేన విభాషా ప్రదేశేషు ప్రతిషేధస్యైవ సంప్రత్యయః స్యాత్
इति भाष्ये आक्षेपः कृतः। तदनन्तरं किमुक्तं? न वा प्रसङ्गसामर्थ्यादन्यत्र प्रतिषेधविषयत्वात्। न वा एष दोषः किं कारणं? प्रसङ्गसामर्थ्यात् प्रसङ्गसामर्थ्याच्च विधिर्भविष्यति इति एवं रीत्या समाहितं। प्रसङ्गः नाम विधिः, तत्सामर्थ्यात् विधिप्रतिषेधयोः पर्यायः भविष्यति इत्युक्तं। पुनः तत्र आक्षेपः कृतः, तदेतत् क्व सिद्धं भवति या अप्राप्ते विभाषा। या हि प्राप्ते विभाषा कृतसामर्थ्यः तत्र पूर्वेण विधिः इति कृत्वा प्रतिषेधस्य संप्रत्ययः स्यात्। प्रतिषेधस्यैव संप्रत्ययः स्यात् इत्युक्तं भाष्ये। तस्य भाष्यस्य अयमाशयः। यद्यपि अप्राप्तविभाषा विषये निषेधबलेन विधेरपि कल्पनं क्रियते, विकल्पः सिद्ध्यति। भवतु कुत्र? विभाषाश्वेः पिद्विषये विधेः अनुमानं। परन्तु प्राप्तविभाषास्थले तस्य सामर्थ्यम् उपक्षीणम्, अतः तत्र प्रतिषेध एव भवति, विकल्पः न भवति इति भाष्यस्य अभिप्रायः। एवञ्च सामान्यशास्त्रप्राप्तनिषेधे विकल्पः इत्युच्यते, तर्हि अनेन भाष्येण विरोधः स्यात्। शास्त्रप्राप्तस्य प्रतिषेधे विकल्प अनङ्गीकारे जैमिनि विरोधः भवति किल इति शङ्का क्रियते। कथं? दीक्षितो न ददाति न जुहोति न पचति इति ज्योतिष्टोमे श्रूयते। अत्र पर्युदासो वा न ददाति इति वर्तते किल, तत्र पर्युदासो वा प्रसज्य प्रतिषेधो वा इति विचारः। अपि तु वाक्यशेषत्वात् इतरपर्युदासः स्यात् प्रतिषेधे विकल्पः स्यात् इति जैमिनेः सूत्रं। प्रतिषेधे विकल्पः स्यात् इति स्पष्टतया उक्तं, तेन विरोधः आगच्छति किल इति शङ्का क्रियते। दीक्षितस्यैव चोदकप्राप्त होमादिविशिष्ट प्रायणीयादिविधानात् पर्युदासः अत्र न संभवति, किन्तु नयः धातुना सम्बन्धात् दीक्षितः दान होम पाक व्यतिरिक्तानि प्राकृतानि अंगानि कुर्यात् इति पर्युदासः स्वीकार्यः इति दीक्षित दान निषेधस्य पर्युदासताधिकरणे जैमिनिना सिद्धान्तितं किल, तेन विरोधः आगच्छति इति चेत् समाधीयते। जैमिनि सूत्रे प्रतिषेध विकल्पः भवति इति अभ्युच्चयः इति मंजूषाकारः अभिप्रैति। कुतः? युक्तिसिद्ध पतंजलि वाक्य विरोधात् इति हेतुं प्रदर्शयति। किंच वाक्यशेषत्वात् इति एकवाक्यत्व संपादनमेव सूत्रकारस्य मुख्यं लक्ष्यम्। अतएव तत् प्रथमतः जैमिनि सूत्रे प्रथमतः गृहीतम्। यदि प्रसज्य प्रतिषेधः तर्हि वाक्यभेदापत्तिः। अतएव एकवाक्यत्वलाभाय पर्युदास इत्यत्रैव ऋषेः तात्पर्यं न तु प्रतिषेधे। अतएव पश्चात् तदुपात्तम् इति ग्रन्थकारस्य अभिप्रायः, मंजूषाकारस्य आशयः। वाक्यशेषत्वात् इत्यस्य एकवाक्यत्वलाभात् इत्यर्थः ग्राह्यः। अत्र शङ्का क्रियते, नवेति विभाषा इति सूत्रे भाष्ये साध्वनुशासने अस्मिन् शास्त्रे यस्य विभाषा क्रियते सः विभाषा साधुः स्यात् विकल्पेन साधुत्वम् इत्युक्तं। समासस्यैव विभाषा क्रियते तेन समासस्यैव विभाषा साधुत्वं स्यात्
समासस्यैव विकल्पेन साधुत्वम् अर्थात समासस्य कदाचित् साधुत्वं कदाचित् असाधुत्वम् आगच्छति किल इति आक्षेपः कृतः। यतः समासः विभाषा क्रियते समासो विभाषा इत्युच्यते तथा सति समासोद्देशेन साधुत्वविधानात् तत्रैव विकल्पः अर्थात एकवारं साधुत्वम् अन्यथा असाधुत्वम् इति आक्षेपः कृतः। तदुत्तरं न विभाषाग्रहणेन साधुत्वमभिसम्बध्यते किं तर्हि समाससंज्ञा अभिसम्बध्यते इति समाहितं। तस्य अयं भावः। को वा अस्य भाष्यवचनस्य अभिप्रायः? तत्तच्छास्त्रैः साधुत्वविकल्पे एकस्यैव शब्दस्य साधुत्वेन धर्मजनकत्वम् असाधुत्वेन अधर्मजनकत्वं स्यात् इति एकस्य धर्मजनकत्वम् अधर्मजनकत्वं विरोधः इति शङ्का। अतः इति शङ्कायां न साधुत्वेन विभाषा सम्बन्धः इति समाधानं। संज्ञायाः श्रुतत्वेन समाससंज्ञा साधुत्वस्य अश्रुतत्वेन श्रुतस्य श्रुतेनैव सम्बन्धः न्याय्यः। अतः न साधुत्व विकल्पः किन्तु समासादि संज्ञा विकल्पः। एवञ्च समान विषये विरुद्धापत्या तत्यागे शंका क्रियते। अतिरात्रे षोडशिनं गृह्णाति इति ग्रहणवाक्यं। तदनन्तरम् अस्य वाक्यस्य धर्मजनकत्वं नातिरात्रे षोडशिनं गृह्णाति इति निषेधः तस्य अधर्मजनकत्वम् इति विरोधः आगच्छति किल इति चेत् समाधीयते उभयत्र संकल्पलक्षणया संकल्पद्वयस्यापि धर्मत्वं बोध्यते तयोरन्यतरस्य च इच्छया परिग्रहः। एवं सर्वत्र स्मार्त वैदिक कर्मसु विकल्पस्थले बोध्यम्। भिन्न विषये प्रतिषेधे कश्चन विशेषः उच्यते। भिन्न विषयस्थले प्रतिषेध विषये द्वयी गतिः। प्रतिषेधं दृष्ट्वा पश्चात् उत्सर्गस्य तद्विषयत्वाभावज्ञाने प्रामाण्यग्रहः इत्येका गतिः। सर्वेभ्यः ब्राह्मणेभ्यः दधिदीयताम् इति कौण्डिन्यवर्ज्यमेव दधिदानम् उपक्रान्तम् इदं सामान्यवाक्यम् उत्सर्गः। तक्रं कौण्डिन्याय इति विशेषः। द्वितीयं विशेषशास्त्रं कौण्डिन्यवर्जित ब्राह्मणेभ्यः दधिदानम् इत्यस्य यथार्थतां गमयति विशेषशास्त्रम्। उत्सर्ग अपवाद नियम निषेधानाम् एकवाक्यता इति अपरा गतिः। यथा तुल्यास्य प्रयत्नं सवर्णं नाझ्यलौ अनयोः एकवाक्यता। एवं रीत्या उत्सर्गस्य अपवादादिभिः एकवाक्यता। यतः अज्जलोः न सावर्ण्यम् अतः तदन्येषामेव तत् एवं रीत्या तत्र वाक्यार्थः बोध्यः। एकवाक्यत्वेन तत्र वाक्यार्थः ग्राह्यः। प्रकृते सर्वेभ्यः ब्राह्मणेभ्यः दधिदीयतां प्रकृतेपि यतः कौण्डिन्याय तक्रम् अतः तदतिरिक्तेभ्यः दधि इति एकवाक्यत्वं। पूर्वोक्तसमन्वये भिन्नवाक्यत्वम्। एवञ्च उत्सर्गापवादस्थले द्वयी गतिः भिन्नवाक्यत्वं क्वचित् क्वचित् एकवाक्यत्वम्। एवं रीत्या प्रतिषेधस्थले द्वयी गतिः दृश्यते इति मञ्जूषाकृता स्पष्टीकृतम् इति।